विषयानंदपूर्णे पुरुषो अणुर्जीवः प्रकट लयम् आसक्तिम् एयिवान् प्रमाप्नुवान्। पुरुषो अणुर्जीवः प्रकटं लयम् आसक्तिम् प्राप्तवान्। तत्रास पराञ्जिखानि वितीर्णे स्वयंभू तस्मात् परान् पश्यति नान्तरात्मन् कश्चित् धीरः प्रत्यगात्मानमैच्छत् आवृत्त चक्षुरमृतत्वमिच्छन्निति श्रुत्या निसर्गतः एव जनानां अभिमृतया प्रसरः भवति वृत्तिना। ततः स्वादुनि प्रकटमेयिवान् लयम्। तत् यः लयः अपि भिन्नतया अनुसन्धेय। लयः नाम प्रमेये लयं भवति। तत्र तेन ऐक्यं प्राप्य प्रमेयेन शब्दस्पर्शरूपरसगन्धादिभ्यः ऐक्यं प्राप्य तत्र प्रविलीयते। एयिवान् लयम् माययां पुरुषो निमीलितः। तत्र लयः प्रमेयकूटौ प्रविलापन विलयः इत्यस्य हेतुः मायया पुरुषस्य निमीलनम्। एवं बहिर्मुखप्रसरतया मायाप्रमातुः अणोः विषयेषु एव लयः भवति। किन्तु पुनर्विद्यया शुद्धविद्यया वृतो यतस्त्वद्धिया त्वत्समावेशेन उन्विशति स्वरूपालोकेन विकसति। पदमे ब्रह्मण आविर्भावात् पदमस्य विष्णुर्लक्ष्मोर् आयुधत्वात् च। तत्र पदम इति प्रसिद्धं तत्र श्रीसूक्तपरिशिष्टे विवर्तते। किं पद्मे स्थितां पद्मवर्णां ताभ्योः बह्वये श्रियम्। पद्मानने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मविलायत पद्म पद्मदलायताक्षी पद्मप्रिये पद्ममनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। तत्र पद्मस्य विष्णोः और पद्मस्य ब्रह्मणः संबंधात् विष्णोः संबंधात् और स्वरूपावलोकेन पदमे द्रपण आविर्भावात् पद्मस्य विष्णु लक्ष्म्योराविर्भावात् च पद्मम् एव जगदारम्भक तत्त्वम् इत्यभियुक्ताः। तत्र पदम इत्यस्य निदानेषु पदम नाम भवति चित्तम्। तो यद्यपि चित्तं पृथक्तया न स्वीक्रियते, आगमिकेषु मनबुद्धि अहंकार इत्येव भवति, तो चित्तम् आनन्दराजानक आनन्दप्रणीते किं भवति खट्त्रिंशत् तत्त्वसन्दोह इति नामधेये ग्रन्थे प्रकृतिरेव चित्तम् इति प्रतिपादितम्। तच्च केषाञ्चित् मतान्तरे प्रकृतिरेव चित्तम् इति प्रतिपादितम्। प्रकृतेः निदानं भवति भगवतः करस्थं पदमं। चित्तं प्रकृतिः मूलप्रकृतिरेव पद्मरूपेण भगवतः विष्णोः हस्ते विष्णुना हस्ते धार्यते। तस्य अभ्यन्तरे जायते ब्रह्म। प्रमेयस्य पदमरुचित्वं साभिप्रायं वर्णितम्। पदमरुचित्वं प्रमेयस्य पदमरुचित्वं यद्वा पदमदलेषु षट्त्रिंशत्तत्त्वानां यद्वा षडध्वानाम् अथवा पञ्चकालानां तेष्वन्तर्वृत्तीनां भुवनानां कल्पनां कृत्वा पदमकोशब्रह्माण्डविबौद्धग्रन्थेषु अस्माभिः पदमकोशान्ते पदमकोशस्य अभ्यन्तरे ब्रह्माण्डकोशः ब्रह्माण्डकोशे सर्वं समाविष्टम्। पुनर्विद्यया परे ब्रह्मणि आविर्भावात् पदमस्य विष्णुलक्ष्मीवायत्वात् च पदमपि परमेन प्रमेय न उपरीयते। प्रमेयस्य साधु पदत्वं विश्वाससमर्थितम् एव। प्रमेये स्वादुत्वं प्रमेये सति किं भवति विषया विनिवर्तन्ते विहिनः रसवर्जं रसमुख्यस्य परं दृष्ट्वा निवर्तते। रसवर्जं रसः अपि परं दृष्ट्वा निवर्तते। तावत्तु केवलं विषयेषु आसक्तिरेव भवति। तत्र विषयेन्द्रियसन्निकर्ष विच्छेदे नैव रसानां निवर्तनं न भवति। अतएव प्रोक्तं भगवता रसवर्जं यस्य परं दृष्ट्वा अमिति प्रभृतिव्यवहारस्य तृप्तेः यदीक्षति एव स्वसंवेदाकारतया स्वात्माभ्युपगमे भवति रसानां वस्तुतः विक्रीडा। तो तावत् बहिर्मुखदशायां स्वादता अर्थात बहिर्मुखतया
शब्दस्पर्शरूप से हरि तो स्वर सत्व भी प्रवृत्ति क्यों शिवमणि समीचीनम शिवमणि संधि लॉगिन फिर तो आप प्रणमन्ते स्वामिचरण अस्मि स्वामिचरण समीचीनम जी जी स्वामिचरण मायायाः पूर्णत्वाख्यादिरूपायाः अतादरूप्य प्रतिभासने बृहती शक्तिर्न केनापि विचारयितुं पार्यते माया तत्वे तत्र उक्तं माया विद्या पुच्छं माया भवति शुद्धविद्यायाः भवति शुद्धविद्यायां द्वेधा स्थितयः परिकल्प्यन्ते एकस्सु चिदा चैत्य आक्रान्तदशा यदा चिदा चैतन्येन चैत्यः चैत्यातिरेकदशायां यदानीं चितिः चैत्यम् आक्रामते तदानीं भवति उन्मेषः अन्तर्मुखतया तत्र भवति उपरितनासु दशसु आरोह इदानीं चैत्यं चिति चैत्येन आक्राम्यते चैत्यं यत्र अतिरिच्यते तदानीं भवति बहिर्मुखतया प्रसरः तो बहिर्मुखतया प्रसरेत तरा अवस्था भवति माया यदि न प्रसृता यावत् न प्रसृता शुद्धविदानीं प्रसृताः तदानीं शून्यप्रमातृकूटौ यद्वा अपरप्रमातृकूटौ भवति निक्षेपः मायायाः पूर्णत्व आख्यातिरूपायाः पूर्णत्वं तत्र आचित्यते पूर्णत्वं पूर्णत्वस्य व्यवच्छेदकत्वं भवति मायातत्वं तस्मिन् दशायाम् अतादुरूप्य प्रतिभासने यथा वेदान्तिनां गृहे अतस्मिंस्तद्बुद्धिः भवति सा अतस्मिंस्तद्बुद्धिः आगमशास्त्रे मायाधस्तनीयेषु तत्र किं भवति अपरप्रमात्रेषु अतस्मिंस्तद्बुद्धिर्भवति रज्ज्वां नास्ति भुजङ्गस्त्रासं कुरुते च मृत्युपर्यन्तम् भ्रान्तेर्महती शक्तिः न विवेक्तुं शक्यते नाम यद्यपि कल्पितः भुजङ्गः रज्ज्वां नास्ति तथापि भयस्वेद कंप वैवर्ण्य पलायनादि विकाराणि तत्र अवस्तुभूतेन सर्पेण स्वीक्रियते भुजङ्गः त्रासं मृत्परि कदाचित् केचन अतीव जवाः एकण्डकेन विद्धाः सतः अपि रज्जुं सर्वभूत्यया गृह्णन्ति स्म सर्वभूतः रज्जुं वीक्ष्य तेभ्यः म्रियन्ते अपि मृत्युपर्यन्तं त्रासं कुरुते भ्रान्तेर्महती शक्तिर्न विवेक्तुं शक्यते नाम तो ये भ्रम इत्यादीनाम् आपादिकायाः मायायाः तत्र अघटन घटनापति यस्याः मायायाः अचिन्त्य शक्तिः केन विवेक्तुं शक्यते इति परमार्थसारे लिखितं भगवता अनन्तेन ये सनकादिभ्यः उपदिष्टम् यथा रज्जौ सर्पोऽयम् इति सर्पाध्यवसायो असन्नपि भयम् आमरणं विदधाति आमरणं नाम अतीव भीरवः ते सर्पार्ये एकवारम् अपि सर्पेण दष्टः स सर्पम् अन्यं सर्पं दृष्ट्वा महता भिया चीत कुर्वन् पलायते चलते चलते इसमें बलूर पड़ा है इस चक्कर से गर्म कर रखम फोटो ठीक है कब से आया जिस शुरू है उसको भी ऐसा वो आप वो शूट है हाँ भाई उसने आपको डाल दी चार भूतिमयं ब्राह्मणी इति कल्पितः प्रवादः प्राणिनः सचेतनान् भीषयति तम् इयं ब्राह्मणी काचित् ब्राह्मणी मृदा असद्गतिं प्राप्ताः भूतयोनौ प्रविष्टाः
तो यम कमपि स्थानं वीक्ष सा एव ब्राह्मणे पुरोहरति मां प्रत्येति सा ब्राह्मणी एव यम कमपि स्थाणुं वीक्ष जनाः अन्धकारादौ एवं सचेतान् भीषयन्ति एवं अन्यद् बहुवपि कल्पना मात्रसारं बिभ्रं विजृम्भितं भ्रान्त्या देहादि आत्मतया अभिमन्यते यया निरन्तरं स्वर्गनरकजन्ममरण प्रबन्धभाजवाः पशवः अनया मायया एव प्रेरिताः पशवः अणवः परप्रमादारः ते सर्वे येषां कृते स्वर्गनरकजन्ममरण इत्यादि प्रबन्धभाजः पशवः भवन्ति न पुनर्परमार्थतः स्वात्मनो धर्मादिकं किञ्चित् विद्यते तो परमार्थतः स्वसंविदाकारतया अहमिदम् इदमहम् अहमिदम् इदमहम् इदमहम् अहमिदम् अहमहम् इति तारतम्येन यत्र पूर्णाहन्तायाः यदानीं स्फारः भवति तदानीं ईदृशी कल्पना एव न विद्यते न पुनः परमार्थतः स्वाद विद्यते तस्य निरवच्छिन्न चिदानन्दयुगनत्वात् तो अस्ति चेत् तत् केवलं भवति मात्रमोद्दगवत् यतोहि अज्ञानिनः बद्धाः जीवाः स्वकल्याणार्थं यत्नं कुर्युः अत एव नरकादिभीतिं जनयन् तान् शिवज्ञाने भक्त्यादौ प्ररोचयितुम् एवं प्रबुद्धानाम् उपक्रमः सुप्रबुद्धानाम् उपक्रमः भवति तया आवृतो अणुः प्रकाशाभिन्नविमर्शरूपया एव विकासम् आप्नुयात् अन्यथा तत्र भगवत्याः ये शरणागताः तेभ्यः एव तेषाम् एव शक्तिपातादिभिः तेषाम् एव बलापाकरणम् और पाशच्छेदनम् और सुसंविदाकारया अवस्थितिः भवति ये स्वपौरुषेण यत्नेन अत्र किमपि न स्यात् यत्र गुरुरेव शक्तिः श्रीगुरुः परमकारणभूता शक्तिः तया शक्तिपातेन पात्रतायाः सती एव शक्तिपातेन ते सर्वे कृतकृत्याः भवन्ति तो एतावता ये प्रमात्र प्रमेय विभागः मायोपरि अवस्थासु अन्तः परिस्पन्दः तद् भगवत्याः कृपया एव भवति कयाचित् कश्चित् साधनादिभ्यः न भवति तत्र साधनापि तत्र किं करिष्यति न हि इच्छानूदनम् अस्य प्रेरकत्वेन वर्तते किन्तु अपि तु आत्मबलस्पर्शात् पुरुषः तत्समो भवेत् ततो इच्छानूदनेन संकल्पशक्त्या यद्वा अन्येन केनापि प्रयत्नेन तत् न भवितुमर्हति सर्वेषाम् एव प्रयत्नानां व्ययकूटौ अन्तर्भावात् तेन भूय एव जटिलाय इदानीं देहोऽयं संविद पीठरूपः तथैव विश्वविद तदुपय पूर्णाभिषेकविधाने लिखितं स्वशरीरे 36 तत्त्वात्मके स्वशरीरे महायोगभ्यं विभाव्य तस्मिन् तस्यां तस्मिन् महायोगपीठोपरि निश्चेष्टदेवता स्तयेत् तो शरीरम् एव भवति योगपीठ शिरसा योगपीठ समन्वता योगपीठे स्थिता गुरुरिव ध्यायते किन्तु संवित्पीठरूपेण तत्र शिष्याणाम् अपि स्वशरीरे संवित् परदेवतायाः 36 तत्त्वात्मकं पीठरूपेण एव भावना विधेया इदं विश्वं चिन्मयपीठरूपम् इति तथ्यं तन्त्रागमसम्प्रदाय समर्थितं लोकोपकाराय विवृण्वन् प्रफुल्ल वर्णननिमेषेण व्याहरति लोकोपकाराय इति स्वयं कृतकृत्या सन् भगवत्याः अनुगृहीतस्य महाकवेः स्वतः कष्टप्रयोजनं नावशिष्टम् तथापि लोकसंग्रहाय एवं श्लोकं प्रणीतवान् कविः सन्ति तत्तदर्थदलशोभितं जहन् तदर्थलशोभितं जहन् निद्रमुच्चितमम्बवारिजम् नेत्रमुल्लसितमम्बवारिजं त्वद्विमर्शमकरन्दनिर्भरम् तद्विमर्शमकरन्दनिर्भरं ईठतां व्रजति यत्र चिन्मयम्
पीठतां व्रजति यत्र चिन्मयम् अहंता इदंतयोर अविभक्त बीज रूपे ये हे अम्ब निद्रमुल्लसितमं पवारिजं निद्राणः अर्थशोभितं जहत निद्रम जहत निद्रम निद्रां विहाय मुकुलितः कुटुमलाकारः सन् सकमलः अर्थदलशोभितं कमलं निद्रां विजहाति और तत्र उल्लसति तः संवित्त कमल संवित् कमलः तत्र परिभाषित संवित् कमलः निरूपितं भगवता भाष्यकारेण समुन्मीलत संवित् कमलमकरन्दैकरस भजे हंसत्वन्तं त्वमपि महतां मानस्य अत्र अर्थदलशोभितं इति अधिकं अर्था एव दलानि अहंत इदन्तयोरविभक्त अहंता भवति प्रकाशाद्वः इदन्ता भवति विमर्शाद्वः उभयोः अविनाभाव अविभक्त बीज रूपं भवति भगवत्याः स्वरूपं षडध्वा कृतिः षडध्वा कृतिः पुरा प्रथमे श्लोके प्रोक्तं षडध्वा किं षडध्वपितरौ श्रये तौ षडध्वपितरौ श्रये षडध्वपितरौ आश्रये इति महाकविः प्रोक्तम् नित्यमुल्लसितमं पारिजं पद्म पुष्पं तत्र निद्रां विजहाति निद्रां परित्यज्य उल्लसति अर्थात प्रफुल्लाकारः भूत्वा ये प्रफुल्ल एव फूल इति देशभाषायां प्रफुल्लम् इत्यस्य भवति पर्यायः यावत् मुकुलितः तावत् भवति कुडुमलः कलिका इति नाम यदानीं विकसति तदानीं भवति उत्फुल्लः उत्फुल्लितः परिदेवतेषु प्रपञ्चे पोट्लिति सर्वजनाः ब्रवीति त्वल्पविमर्शं मकरन्दनिर्भरं तत्र प्रत्यवमर्शात्मकं यः मकरन्दः भवति मकरन्दः चरवणः आस्वाद स्व आत्मरति आत्मक्रीडः आत्ममिथुनः जीवन्मुक्तः स्वसं आनंदे विश्रांति चरवणादि क्रमे त्वद् विमर्शमकरन्द तत्र निर्भरः हम स्वात्मावजन्य सौख्ये सनितया तत्र निर्भरः चिन्मयं पीठतां व्रजति चिन्मय चिदानंद रूप विश्वमेव तत्र पीठरूप आविर यथा ये कामपीठः पूर्णगिरिपीठः जालन्धरपीठः उद्यानमेव अस्य पीठः भवति पीठतां विश्वमेव तत्र पीठतां व्रजति यद्यपि श्रीचक्ररूपे अस्मिन् शरीरचक्रे काम पूर्ण जकाराख्य इत्यादि इतर बाण स्वयंभूलिंगाधिष्ठितं चक्रपीठलिंगं रुद्रादिभिः प्रतिष्ठितं भावना चक्रं विराट अत्र चक्रम भावचक्रम भावनाचक्रम यथा एक कंप्यूटर व्यापार जानाति शिवम मुनि जी जी स्वामी चरणं मुनि जी एक कंप्यूटरे एकः भवति संगणकयन्त्रं स्थूलम् अपरः भवति तस्य HC इति नामधेयः हाइपोथेटिक कंप्यूटर तत्र स्थूलं किमपि न भवति सर्वं मनसि एव भवति एवमेव अत्र ये बाह्यचक्रार्चनादौ ये निष्णाताः तेभ्यः बाह्यचक्र पूजातः अभ्यन्तरे चक्रे शनैः अभ्यन्तरचक्रे तेषां प्रसक्तिरभवत् ये अभ्यन्तरचक्र एव भावनाचक्र एवं मूर्तद्वयं भावनापरः जीवन् मुक्तो भवति अस्य एक भावनोपनिषत् इति नामधेयः ग्रन्थः वर्तते
तस्मिन् तस्योपरि पदपादाचार्यस्य व्याख्या भी वर्तते। तो भावना चक्रम विराजिते चक्रलिंगपीठमुद्रितं तत्र अर्धदलशोभिते कमले प्रफुल्लिते उत्फुल्लिते कमले तत् भावचक्रम भावनाचक्रम विराजिते तत्रापि विश्वस्यैव चक्रात्मना रूपणे संपूर्णं विश्वं विश्वम् आगमिकानां मते विश्वं पुरादिलोकः यद्वा सम्पूर्णं यत्किमपि विद्यते तत् पंचभूतात्मकं वा तद्विश्वं न भवति षट्त्रिंशत् तत्त्वात्मकं विश्वं तस्य कमलस्य उत्फुल्लस्य समितकमलस्य कर्णिकायां विश्वं समाविष्टम् तस्मिन् विश्वे स एव तदैव भवति भगवत्याः चिन्मयं पीठम् चिन्मयं पीठं कल्पयित्वा भावनया सा सत्यः फलदम् तो यत् अत्र केवलम् अत्र साफल्यम् एव प्रामुख्यं भवति तान्त्रिकेषु प्रयोगेषु भावनया एव भावनादार्ढ्यात् निश्चयदार्ढ्यात् सिद्धिः त्रैपुरसिद्धान्ते भावनादार्ढ्येनैव सिद्धिर्भवति तो भावनया एव सत्यः फलदं भवति भक्तक भक्तकवेराशय प्रतिभाते ये आशयः अत्र निगूढं वर्तते अतएव ये व्याख्यात्रिणा विदुषा तत्र सम्यक् विविच्य प्रतिपादितम् इदानीम् अखण्डं मद्वयम् अहन्तात्मकं प्रकाशविमर्शसमरसीभूतं शाक्तं तत्त्वं कालीनयप्रकाशनव्याजेन स्तौति अत्र श्रीक्रमः वर्तते आज्ञायाः क्रमः वर्तते क्वचित् उभयोः तारिण्याः क्रमः वर्तते सादिविद्या कादिविद्या आदिविद्या सहादिविद्या तो एवं विधाः स्वस्वसम्प्रदायानुरोधेन स्वस्व तत्र किमासीत् अर्थित्वाधिकारो वैदुष्य और शास्त्र युदास पर्युदास तारतम्येन स्वस्वक्रमम् आसाद्य एव जनाः कृतकृत्या भवन्ति अत्र देव्याः प्रकाशनव्याजेन कालीनयप्रकाशनव्याजः भगवत्याः आज्ञायाः नयः अर्थात् तेषां समयाचारादीनां तत्र प्रकाशनम् अत्र किं किं भवति यथा महात्रयसिद्धान्ते एवमेव कालकर्षिण्याः सिद्धान्ते किं वर्तते तत् अस्य प्रकाशनव्याजेन स्तौति अन्यत्र तु प्रकाशनप्राकट्यात् निरयः यदि आगमरहस्यं कश्चित् साधकः अदीक्षितं प्रति प्रकटीकुर्यात् तेन साधकस्य नरके निपातः भवति इति आगमशास्त्रे परशुरामकल्पादौ लिखितम् तो अत्र प्रकाशनव्याजेनैव भगवत्याः स्तवनव्याजेनैव ये अस्य एतेषां समयाचारान् अपि भङ्ग्या अस्मिन् श्लोके निरूप्यते त्वं मलत्रयविलापिनी शिवे त्वं मलत्रयविलापिनी शिवे पूर्णपीठमहमात्मकं श्रिता पूर्णपीठमहमात्मकं श्रिता शुद्धभानुतनुरद्वयप्रधा शुद्धभानुतनुरद्वयप्रथा आनन्दसाररसवाहिनी सताम् आनन्दसाररसवाहिनी सताम् हे शिवे त्वं क्वश्रिता पूर्णपीठं श्रिता पूर्णपीठम् अलङ्कुरुते पूर्णपीठं कीदृशम् अहमात्मकम् अहमर्धात्मकम् अकारम् आरभ्य मकारपर्यन्तं भवति अहमः अहमर्थ अहमर्धे संपूर्णम् इदन्तायाः प्रविलापनं तो प्रविलापिनी शिवे मलत्रयैः संकोचमापन्न एव शिवः परप्रमाता सन्नपि अपरप्रमात्र कूटौ कञ्चुकितः जायते तो हे शिवे त्वं मलत्रयं मायेयम् आणवमलं भवति यत्र स्वरूपतः परिच्छिन्नत्व आणवः अणुभावम् आणवमलवशात् संकुचितः प्रमाता स्वल्पभावं प्राप्त मायीयं मलं भिन्नवेद्यप्रथात्मकं मायीयं मलं
तृतीयं भवति कारमकं शुभाशुभवासनामयत्वं तु त्रयाणां बलानां एकमुष्ट एव प्रविलापनं भवति भगवत्याः शक्तिसञ्चारादि त्वं मलत्रय विलापिनी शिवे हे शिवे त्वं मलत्रय विलापिनी और मलत्रयम भवति भिन्न वेद्य प्रथात्वम और शरीरादिषु अहदेह अहम भाव इत्यादि परिच्छेद हेतुभूता शुभाशुभ कर्म वासनामयत्वम तो एवं त्रिविधम मल तत्र प्रसर हेतुभूतम मलम स्वस्मिन् प्रविलापयति और तदनन्तरम अब प्रविलापिते मलत्रये किं भवति इदन्तायाः अहमी कार्ष्ण्येन प्रविलापनं पूर्णपीठम तो अहमात्मकं पूर्णपीठम् अत्र भंग्या कस्मिंश्चित् प्रक्रियासु एवं अपि वर्तते कामपीठे कामगिरिपीठे किञ्चित् आणवं मलं वर्तते पूर्णपीठे भवति मायीयं मलम् और जालन्धरपीठे भवति कार्मणं मलं तदनन्तरं एतेषां पीठग्रन्थित्रयाणां भेदे शिवे स्वसंविदाकारतया पीठे पूर्वे पीठे पीठं भगवती आश्रयति श्रितानां तत्र विराजमाना शुद्धभानुतरुणत्वय प्रधा तत्र शुद्धभानुतनुः शुद्ध भानुः अत्र अस्य रूढ्यर्थः सूर्यः न स्वीक्रियते भानु नाम भातनुः भानुतरुः भातनुः अर्थात् स्वप्रकाशात्म वपुषा शुद्ध इदन्तायाः लेशमात्रम् अपि यत्र इदन्ता कलङ्कस्य नास्ति तादृशं शुद्धपूर्णाहंता स्वप्रकाशात्म शरीरेण अद्वयप्रधा अद्वैत तत्र सद्वितीयत्व स्पर्शवर्याया अद्वितीय प्रधा रूप आनंद सारः तस्य सतां गुरुशास्त्र सज्जन संपर्कादिभिः त्वया च ये सार्गाः उपकृताः तेभ्यः एवं अद्वय प्रथा आनंद सार रसवाहिनी अद्वय प्रथा प्राप्यते पुनः कीदृशी सा अद्वय आनंद रसवाहिनी प्रथा शुद्धभानतनुः स्वप्रकाशात्मना केवलं तत्र सुसंविदाकारतया अवस्थितिर्भवति और प्रमात्र प्रमाण प्रमेय भेदः तत्र न विद्यते केवलं सुसंविदाकारतया स्वमहिमनि अवस्थिति विश्रांति चमत्कृति अवस्थां प्रापयति ताद् सतां कृते नाम ये तत्रापि यं कमपि तद्भावं न नयति किं तत्र उच्यते येषां यावत् अर्थित्वाधिकारत्वं विना ईश्वरः वैषम्यनैर्घृण्ये अस्य अग्रे अध्यस्यामः श्रीखण्डभाष्ये ईश्वरः पशवः अपि ये पशुभावं प्राप्ताः ये गुरुणा उपकृताः शिशवः तेषामेव पाशच्छेदनादि अध्वशोधनादिविधौ मलत्रयापाकरणादिविधौ ईश्वरः तं स्वभावं प्रापयति ईश्वरी शक्ति वा तेषां दीक्षादि संस्कारान् विधाय तान् ऐश्वर्यम् ईश्वरभावं प्रापयति ईश्वरभावं प्राप्ताः तेषां ते शुद्धभानुत्वनु सुप्रकाशात्मना अवतिष्ठन्ति किन्तु सत्तां कृते एवं भवति ये शक्तिपादादि अनुग्रह पात्रत्वं येषां ते भवति हे शिवे स्वाभाविक शब्दराशि रूपात्मना प्रकाश विश्राम भूमि मलत्रयस्य आणवमायीय कार्मरूप प्रविलापिनी विलयकारिणी अहमात्मकं प्रकाशस्यात्मविश्रान्तिरिव इति अस्ति स्वातन्त्र्यं कर्तृत्वं मुख्यमैश्वर्यं पर्याय एतद्दशम् अहमात्मकं पूर्णपीठं स्थितः अत्र पूर्णपीठम् अहमात्मकं पूर्णपीठं ये काम पूर्ण जकार कोड्यानि ये का पूजाओ इति संकेते यत् पूर्णपीठं तस्य अंतर्प्रसंगः नास्ति पूर्णपीठं नाम पूर्णाहंतारूपपीठे अहं शुद्धाहंतारूपे पीठे शुद्धभानुः प्रकाशात्मा शिवः तस्य शरीरं तस्य भावं प्राप्नोति शिवस्य भास्कर रूपत्वं तदभिन्न विमर्शस्य मरीचि रूपत्वं तत्र केवलं ये एवं रूपकम् एव वर्तते
निज प्रवेक निज मणि निज प्रकाश प्रवेक निचुलित मणिवत परम शिव तत्र स्वविमर्श रश्मि निचुलितः शिव एवं प्रतिभाति। शिव नाम स्वयं रश्मिषु मरीचिषु वसत्सु सूर्यस्य प्रधानं न भवति। एवमेव प्रत्यवमर्श रश्मि हीन्द्रचुलितस्य शिवस्य एव भारूपत्वं भवति। कथं स्वशक्तिचक्र विभव प्रभवं शंकर बुधुकः केवलं शंकरी उत्कृष्टत्वापसद्वितीयत्वाभावात् नन्त्रिनम्योत्कृष्टत्वापकृष्टत्वतारतम्याभावात् परमेश्वरे तत्र नति नमनं न संभवति। अत एव परमेश्वरस्य नन्त्रिनम्य भावः भावस्य अपादयन्ति भवति। तया स्वशक्तिचक्र विभव प्रभवं स्वशक्तिचक्र वैभव न वैभवी तम धर्म ता ता वै नहीं ना ता की तरह से पूजा टेंशन ये गई तो तंत्र यो यजन कर्म कर्म चिदुरस सर्वेषु दुर्भाव सीधर पीडितस after he was spirit husband stumble one of the so Nara Yandaraha he was विमर्श कहूँगा
प्रणाम गुरु जी। आवाज आवाज आ रही है मेरी बॉबी? गुरु जी, स्वामी जी का फोन आया था, वहाँ नेट का ही प्रॉब्लम हो गया है गुरु जी, अब पाठ कल चलेगा। चल ठीक प्रणाम गुरु जी, प्रणाम। ठीक है, जय खुश रहो। जय प्रणाम गुरु जी। जय गुरु जी, अस्तु।